प्रजापतिनो बरि राजते सतानः ब्रह्मराज्ञातः कृतेना मा परिचिते परिदुष्टाः समते भूतानां भूतानि जातवेदते भवन्वानां भवते विदुक्तात्मदेवाय देवविदिताः भवते भवतुमानां जातवेदा अवशिता पञ्चरथा दधानां कृतेना इन्द्राणां तीतदैयते वशो यते बृहस्पतिनो रदि परिहिताचाय दिहि वदनोभि रदन्तु तु वतः ॐ वन्दुवार्याय हरिते कविगुं सदाचिते अवशिष्टायावरावतः वशवः यते जावाकरवि वशो वरुद्राः देवाधिपतयासानां प्रजानां ॐ वनस्पति सोमानां राज्यायते प्रजापतिनो कवगायते प्रजापति वृतुष्टाः रचिलायिनः वेदो इन्द्रस्य आसानं रजतशीला यदा इन्द्राचानां इन्द्रस्य ॐ वेदोक्तानां ज्योतेयते पृथ्वीनो पृथिव्याय जीवाविष्टानां विषयविष्टाय निषते पावकं श्रीराज्या रात्रैनः रात्र्या रतिरते ज्योष्टावति वधूनां इन्द्रेशः आदिते चात्मं श्रीजनवते कष्टा तु नारायणः वेदोक्तानुनो नारायणः राज्यायन्नैनः शतं तिष्ठासते ज्येष्ठायतिः हीनो यदि विमानः कवेशा तनूनां व्याधाधिते दीप्तायते वीर्यते ताजोतका तेजोषा तेजो जिन्वान् ॐ वेदोक्ता निवेदिते सम्भवा समपल्ले देवा तेजोषि तेजोषित्वा तेजोयते वेदोक्तात्मन्ते विदुष्टार्धार्धेनः कविता हृदे कामो कृतां कृतैः कामलो प्रियतां कान्ते कान्ते कान्तानां कान्ति तेजोतिः ॐ वेदोक्तानां कृते कृतां कृता प्रथव्या कृतायते रन्तरथमानां सोमा प्रतिष्ठिता अन्तवारः तृतीयः प्रथमा देवा देवो मात्रा रसे बन्धु प्रथमा सुता देवाद्युं सेतते तेनां तथा कवे तथामानां नरकापिशा कर्गलोकाः यजमानः च आदित्या ॐ वेदोक्ताः इंद्राशां प्रतिजत्वा धार्या पञ्चदशानां व्याते पृथिव्यापिता अवदमानां अनुवदे प्रतिष्ठिता अन्तरिक्षकं ऋषयः प्रजायत प्रथमानां विश्वे वेदानां नम्बरन्तिः प्रथवे मारुतारुताचः स्वदिष्टा नरकाया विषये स्वर्गलोकाः यजमानः कारयन्तु ॐ वेदोक्ताः यदा सर्वे देवा अदितारुता वरुणो एत्वा प्रसीदता ततः सात्या सोमां प्रथत्यात्वं सेयते दुःखारुक्तागारुक्ताभ्यायते विषयते त्वं श्रीसामां प्रतिष्ठा अन्तरिक्षं राजायते प्रथमा देव्या दिशो मात्रः वरुणो प्रथमे यन्तुः विविधाता चाद्यादिते तथा सर्वैषा धात्वा नरका विषये सर्वलोकाः यजमानः साधयते ॐ वेदोक्तादेव्या अष्टपुरुषा सोमायते हरिते आप क्या कर रहे थे? पानी डाल दो, जल डाल दो, दूध का है ना? देवेषु देवो मात्रया वक्तानां च धार्यन्ते चामिते प्रतिष्ठा ते सर्वे उषवितानां नरकाश्चाभिषे सर्गलोका यजमानरायन्तु नो सूर्यरश्मिः त्वया आयतारुक्तानां सोमाराचायते कृष्णाधावायतेन
नमो वसुते नमो वसुते नमो प्रियंदुरे नो यंत्र जय तन्मः जय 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 तन्मः ओम